महाविष्णु स्तुति। नमस्तुभ्यं भगवते वासुदेवाय धीमहि प्रद्युम्नाय निरुद्धाय नमः सङ्कर्षणाय च नमो विज्ञानमात्राय परमानन्दमूर्तये आत्मा रामाय शान्ताय निवृत्तद्वैतदृष्टये। त्वद्रूपाणि च सर्वाणि तस्मात् तुभ्यं नमो नमः। हृषीकेशाय महते नमस्ते नन्दमूर्तये। यस्मिन्निदं यतश्चैतत् तिष्ठत्यग्रे विजायते मृण्मयीं वहसि क्षोणीं तस्मै ते ब्रह्मणे नमः। यन्न स्पृशन्ति न विदुर्मनो बुद्धीन्द्रियासवा अन्तर्बहिस्त्वं चरति व्योमतुल्यं नमाम्यहम्। ॐ नमो भगवते महापुरुषाय महाभूतपदये सकलसत्त्वभावि व्रीढनिकर कमलरेणुत्पलनिभधर्माख्यविद्यया चरणारविन्दयुगल परमेष्ठिन् नमोऽस्तु ते। नमस्तुभ्यं भगवते वासुदेवाय धीमहि प्रद्युम्नाय निरुद्धाय नमः सङ्कर्षणाय च नमो विज्ञानमात्राय परमानन्दमूर्तये आत्मा रामाय शान्ताय निवृत्तद्वैतदृष्टये। त्वद्रूपाणि च सर्वाणि तस्मात् तुभ्यं नमो नमः। हृषीकेशाय महते नमस्ते नन्दमूर्तये। यस्मिन्निदं यतश्चैतत् तिष्ठत्यग्रे विजायते मृण्मयीं वहसि क्षोणीं तस्मै ते ब्रह्मणे नमः। यन्न स्पृशन्ति न विदुर्मनो बुद्धीन्द्रियासवा अन्तर्बहिस्त्वं चरति व्योमतुल्यं नमाम्यहम्। ॐ नमो भगवते महापुरुषाय महाभूतपदये सकलसत्त्वभावि व्रीढनिकर कमलरेणुत्पलनिभधर्माख्यविद्यया चरणारविन्दयुगल परमेष्ठिन् नमोऽस्तु ते। नमस्तुभ्यं भगवते वासुदेवाय धीमहि प्रद्युम्नाय निरुद्धाय नमः सङ्कर्षणाय च नमो विज्ञानमात्राय परमानन्दमूर्तये आत्मा रामाय शान्ताय निवृत्तद्वैतदृष्टये। त्वद्रूपाणि च सर्वाणि तस्मात् तुभ्यं नमो नमः। हृषीकेशाय महते नमस्ते नन्दमूर्तये। यस्मिन्निदं यतश्चैतत् तिष्ठत्यग्रे विजायते मृण्मयीं वहसि क्षोणीं तस्मै ते ब्रह्मणे नमः। यन्न स्पृशन्ति न विदुर्मनो बुद्धीन्द्रियासवा अन्तर्बहिस्त्वं चरति व्योमतुल्यं नमाम्यहम्। ॐ नमो भगवते महापुरुषाय महाभूतपदये सकलसत्त्वभावि व्रीढनिकर कमलरेणुत्पलनिभधर्माख्यविद्यया चरणारविन्दयुगल परमेष्ठिन् नमोऽस्तु ते।